श्री गणेशाय नमः। शनैश्चर स्तवराजस्तोत्रम्। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येयं चकारस्तवमुत्तमम्। शिरो मे भास्करः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। गृहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णा पात्वखिलं वपुः। रक्षामेतां पठे नित्यं शौर्यैर्नाम बलैर्युतां। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिखीकण्ठनिभो नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः। नीलांशुक्रोदनो रौद्रो दीर्घ श्मश्रुर्जटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। गृहराजा कराली च सूर्यपुत्रो रविशशी। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहु कृतान्तो नैऋतस्तथा। शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालयिता राज्येशो राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्मविधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिदृक्षदयिता त्रयोदशतिथिप्रियः। तिथात्मा तिथिगणो नक्षत्रगणनायकः। योगिराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः। समीपुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः। नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्छयच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां शौर्यच्छायासुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। कृत्वा पूजां पठेन् मर्त्यो भक्तिमान्यः स्तवं सदा। विशेषतः शनिदिने
पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरे तदास्तवमिमं पठेत् पूज्येद्यः शनिं भक्त्या समे पुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद् विमुच्यते पादायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येयं चकारस्तवमोत्तमं शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णा पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौर्यैर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखीकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिकोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुक्रोदनो रौद्रो दीर्घ श्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजा कराली च सूर्यपुत्रो रविशशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्येशो राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः
शतभिदृक्षदयिता त्रयोदशी तिथि प्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगिराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः समीपुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्छयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरैश्छायासु तस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन् मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरे तदा स्तवमिमं पठेत् पूज्येद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद् विमुच्यते पादायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येयं चकारस्तवमोत्तमं शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णा पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरैर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखीकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिकोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुक्रोधनो रौद्रो दीर्घ श्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजा कराली च सूर्यपुत्रो रविशशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च
ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्येशो राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिदृक्षदयिता त्रयोदशी तिथि प्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगिराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः समीपुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्छयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरैश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन् मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरे तदा स्तवमिमं पठेत् पूज्येद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद् विमुच्यते पादायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येयं चकारस्तवमोत्तमं शिरो मे भास्करः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखी कण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णा पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरैर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः
शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलच्छाया हृदयनन्दनः कालदृष्टिकोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुक्रोधनो रौद्रो दीर्घ श्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजा कराली च सूर्यपुत्रो रविशशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहु कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्येशो राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु गृहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिदृक्षदयिता त्रयोदशतिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगिराशिर्मुहूर्तात्मा कर्ता दिनपति प्रभुः समीपुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासाः क्रियासिन्धुर्नीलाञ्जनच्छयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरैश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरे तदा स्तवमिमं पठेत् पूज्येद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखाद् विमुच्यते पादायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा।